ಅಖಂಡ ಮಂಡಲಾಕಾರಂ ವ್ಯಾಪ್ತಮ್ ಎನ ಚರಾಚರಂ ತಪ್ಪದಂ ದರ್ಷಿತಮ್ नमः तस्मै गुरवे नमः श्रीरामकृष्णः महिमचरणम् अहो अत्र महानौकां पश्यन्नस्मि सर्वे हसन्तः सन्ति अत्र अस्माभिः केवलं लघु लघु नौकानां प्रतीक्षा क्रियते परन्तु अत्र महानौका आगता अस्ति किन्तु एषः वर्षाकालः इति जानामि हासः परमहंसः महिमचरणं अन्नदानमिति यत् तत् भगवतः सेवा इव एव खलु देवः सर्वेषु भूतेषु अग्निरूपेण अस्ति जनेभ्यः अन्नदानं नाम अन्तर्यामिने तस्मै अर्पणम् इव एव किन्तु दुष्टेभ्यः इत्युक्ते व्यभिचारादिपातककर्तृभ्यः अन्नदानं न करणीयं ते यत्र उपविशन्ति तत् स्थलं सप्तपादगाधमितम् अपवित्रं भवति कदाचित् हृदयः स्वग्रामस्थेभ्यः बहुभ्यः भोजनं दत्तवान् तेषु बहवः अतीव दुष्टाः अहं हृदूम् अत्र शृणु त्वम् एतादृशेभ्यः भोजनं ददासि चेत् अहं तव गृहात् प्रस्थानं करोमि इति महिमचरणम् पूर्वं त्वया भृशम् अन्नदानं क्रियते इति मया श्रुतमस्ति परन्तु इदानीं त्वया तथा न क्रियते संसारस्य व्ययः अधिकः जातः अस्ति वा हासः इदानीं गृहस्य दक्षिणवरण्डे भोजनार्थं सिद्धता कृता अस्ति परमहंसः महिमचरणं त्वम् अन्तः गत्वा ते किं कुर्वन्तः सन्ति इति पश्य शक्यते चेत् परिवेषणकार्ये तेभ्यः किञ्चित् साहाय्यं कुरु इति अवदत् महिमचरणः अस्तु इति उक्त्वा पाकशालां प्रति गतवान् शीघ्रं प्रत्यागतवान् परमहंसः भक्ताः च आनन्देन भुक्त्वा इदानीं विश्रान्तिं स्वीकुर्वन्तः सन्ति अपराह्णे द्विवादनसमये ब्राह्मसमाजीयः प्रतापमजुमदारः प्रकोष्ठं प्रविश्य परमहंसं नमस्कृतवान् परमहंसः अपि शिरः अवनमय्य तस्मै प्रतिनमस्कारं कृतवान् इदानीं तौ संलपन्तौ स्तः प्रतापः महाशय वातावरणे किञ्चित् परिवर्तनं प्राप्तुम् अहं डार्जिलिङ्ग् गतवान् आसम् श्रीरामकृष्णः किन्तु तव शरीरारोग्यम् उत्तमम् अभवत् इव न भासते किल तव किम् अभवत् प्रतापः केशवसेनेन प्राप्तः रोगः एव ममापि आगतः अस्ति इदानीं केशवसेनस्य विषये वक्तुम् आरब्धवन्तौ स्तः प्रतापः ಕೇಶವೇ ಬಾಲ್ಯಕಾಲಾದಪಿ ವೈರಗ್ಯಸೀತ್ ಸಹ ಕ್ವಾಚಿತ್ತೆಯ ಕ್ರೀಡಾ ಪ್ರವರ್ತತೇಸ್ಮ. ಯದಾ ಸಹ ಹಿಂದು ಕಾಲೇಜ್ ಮಧ್ಯೆ ಪಠತಿ ಸ್ಮ ತೇಂದ್ರೆ ಸಹ ತೇಹ ಅವರ್ಧತ

बाह्यज्ञानशून्यः भवति स्म गृहस्थेभ्यः धर्मपरिचयदानमेव तस्य जीवनस्य चरमलक्ष्यमासीत् सम्प्रति कस्याश्चित् महाराष्ट्रमहिलायाः विषये संलापः आरब्धः प्रतापः अस्माकं देशस्य काश्चन महिलाः विलायितिम् इङ्ग्लेण्डं गत्वा आगतवत्यः सन्ति तथा गत्वा आगतवतीषु कापि महाराष्ट्रमहिला महती पण्डिता इदानीं क्रैस्ता अभवत् महाशय तस्याः नाम भवान् श्रुतवान् अस्ति वा श्रीरामकृष्णः न किन्तु त्वया उक्तं श्रुत्वा मम भासते लोकमान्या भवितुं तस्याः इच्छा स्यात् इति ईदृशः अहङ्कारः उत्तमः न अहं कुर्वन्नस्मि इति भावना अज्ञानात् किंतु हे भगवन त्वमेव सर्वस्य कर्ता इति भावना ज्ञानात् जायते भगवान एकः एव कर्ता अन्ये सर्वे अकर्तारः